आप सभी संस्कृतनिष्ठ शुद्धि श्रोताओं का काव्यामृतम इस आमुख पटल पर हार्दिक स्वागत एवं अभिनंदन है। आज हम लोग रघुवंश द्वितीय सर्ग, जो कि महाकवि कालिदास प्रणीत है, ऐसे महाकवि कालिदास प्रणीत रघुवंश द्वितीय सर्ग के पारायण को करने के लिए उपस्थित हुए हैं। मित्रों, जैसा कि आप लोग स्क्रीन में देख पा रहे होंगे, श्लोक इस प्रकार से निरूपित किए गए हैं। अथ प्रजानामधिप प्रभाते जाया प्रतिग्राहित गंधमाल्यम वनाय पीत प्रतिबद्धवत्साम यशोधनो धेनुमृषेर्मुमोच तस्याः खुरन्याशपवेत्रपांसुम् अपांसुलानां धुरिकीर्तनीया मार्गं मनुष्येश्वर धर्मपत्नी श्रुतेरिवार्थं स्मृतिरन्वगक्षत् निवर्तराजादयितां दयालुस्तां सौरभीं सुरभिर्यशोभिः पयोधरीभूतचतुः समुद्रां जुगोपगोरूपधरामि वोर्वीं मृताय तेनानुचरेण धेनोर्न्यषेदिशेषोऽप्यनुयायि वर्गः न चान्यतस्तस्य शरीररक्षा स्ववीर्यगुप्ता हि मनोः प्रसूतिः आस्वादवद्भिः कवलैस्तृणानां कण्डूयनैर्दंसनिवारणैश्च अव्याहतैः स तस्याः सम्राट् समाराधन तत्परोऽभूत् स्थितः स्थितामुच्चलितः प्रयातां निषेदुषीमासनबन्धधीरः जलाभिलाषी जलमाददानां छायेव तां भूपतिरन्वगक्षत् सन्न्यस्तचिह्नामपि राजलक्ष्मीं तेजो विशेषानुमितां दधानः आसीदनाविष्कृतदानराजिरन्तर्मदावस्थ इव द्विपेन्द्रः लताप्रतानोद्ग्रथितैः सकेशैः रथेज्यधन्वा विचचारदावं रक्षापदेशान्मुनिहोमधेनोर्वन्यान् विनेष्यन्निव दुष्टसत्त्वान् विसृष्टपार्श्वानुचरस्य तस्य पार्श्वद्रुमात पाशभृताशमस्य उदीरयामासुरिमोन्मदाना मालोकशब्दं वयसां विरावैः मरुत्प्रयुक्ताश्च मरुत्सखाभं तमर्चमारादभिवर्तमानम् अवाकिरन् बाललताः प्रसूनैराचारलाजैरिव पौरकन्याः धनुर्भृतोऽप्यस्य दयार्द्रभावम् आख्यातमन्तः कर्णैर्विशङ्कैः विलोकयन्त्यो वपुरापुरक्षणां प्रकामविस्तारफलं हरिण्यः सकीचकैर्मारुतपूर्णरन्ध्रैः कूजद्भिरापादितवंशकृत्यं शुश्रावकुञ्जेषु यशस्वमुच्चैरुद्गीयमानं वनदेवताभिः प्रक्तस्तुषारैर्गिरिनिर्झराणां मनोकः प्रक्तस्तुषारैर्गिरिनिर्झराणां मनोकः कंपितपुष्पगन्धि तमातपकलान्तमनातपत्र माचारपूतं पवनस्य सेवे ससामवृष्ट्यापि विना दवाग्नि राशिद्विशेषा फलपुष्पवृद्धि ऊनं न सत्त्वेष्वधिको बबाधे तस्मिन् वनं गोप्तरिगाहमाने सञ्चारपूतानि दिगन्तराणि कृत्वा दिनान्ते निलयाय गन्तुं प्रचक्रमे पल्लवरागताम्रा प्रभापतङ्गस्य मुनेश्च धेनो तां देवतापेत्रतिथिक्रियार्था मन्वाग्ययौ मध्यमलोकपालः बभौ च सा तेन सतां मतेन श्रद्धेव साक्षाद्विधिनोपपन्ना सपल्वलोत्तीर्णवराहयूथान्यावाशवृक्षोन्मुखबर्हिणानि ययौ मृगाध्यासितसाध्वलानि श्यामायमानानि वनानि पश्यन्
आपीन भारोद्वहन प्रयत्नाद् दृष्टिर्गुरुत्वाद् वपुषो नरेन्द्रः उभाबलञ्च क्रतुरञ्चिताभ्यां तपोवनावृत्तिपथं गताभ्यां वसिष्ठधेनोरयुयायिनं तम् आवर्तमानं वनितावनान्तात् पपौ निमेषालसपक्ष्मपङ्क्ति रूपोषिताभ्यामिव लोचनाभ्यां पुरस्कृतावर्त्मनि पार्थिवेन प्रत्युद्गता पार्थिवधर्मपत्न्या तदन्तरे सा विरराजधेनुर्दिनक्षपामध्यगतेव सन्ध्या प्रदक्षिणीकृत्य पयश्वनीं तां सुदक्षिणा साक्षतपात्रहस्ता प्रणम्य चानर्च विशालमस्याः शृङ्गान्तरं द्वारमिवार्थसिद्धेः वत्सोत्सुकापेस्तमिता सपर्यां प्रत्यग्रहीत्सेति ननन्ततुस्तौ भक्त्योपपन्ने सुहितद्विधानां प्रसादचिह्नानि पुरः फलानि गुरोषदारस्य निपीड्य पादौ समाप्य सान्ध्यं च विधिं दिलीपः दोहावसाने पुनरेव द्रोग्ध्रीं भेजे भुजोक्षिन्नरिपुर्निशर्णां भेजे भुजोक्षिन्नरिपुर्नशर्णां तामन्ति कन्यास्तबले प्रदीपा मन्वास्य गोप्ता गृहिणी सहायः क्रमेण सुप्तामनुसं बिबेश सुप्तोत्थितां प्रातरनूदतिष्ठत् इत्थं व्रतं धारयतः प्रजार्थं श्रमं महिष्या महनीयकीर्तेः सप्तव्यतीयुस्त्रिगुणानि तस्य दिनानि दीनोद्धरणोचितस्य अन्नेद्युरात्मानुचरस्य भावं जिज्ञासमाना मुनिहोमधेनुः गङ्गाप्रपातान्तविरूढसस्पं गौरी गुरोर्गह्वरमाविवेश साधुस्प्रधर्षा मनसापि हिंस्रैर्रित्यर्दिशोभा प्रहिते क्षणेन अलक्षिताभ्युत्पतनो नृपेण प्रसह्य सिंहः किल तां चकर्ष तदीयमाक्रन्दितमार्तसाधोर्गुहानिबद्धप्रतिशब्ददीर्घं रश्मिस्विवादाय नगेन्द्रशक्तां निवर्तयामास नृपस्य दृष्टिं सपाटलायां गवितस्थिवांसं धनुर्धरः केसरिणं ददर्श अधीत्यकायामिव धातुमय्यां लोधद्रुमः सानुमतः प्रफुल्लं ततो मृगेन्द्रस्य मृगेन्द्रगामी वधाय वध्यस्य सरं शरण्यः जातानि संगो नृपतिर्निसंगात् दुद्धर्तुमैच्छत्प्रसभोद्धृतारिः वामेस्तरस्तस्य करः प्रहर्तुर्नखप्रभाभूषितकङ्कपत्रे शक्ताङ्गुलिः सायकपुङ्ख एव चित्रार्पितारं भैवावतस्ते बाहुप्रतिष्ठं भविवृद्धमन्यु अभ्यर्णमागस्कृतमस्प्रसद्भिः राजाश्वतेजो विरदैह्यतान्तर्भोगीव मन्त्रौषधिरुद्धवीर्यः तमार्यगृह्यं निगृहीतधेनुर्मनुष्य वाचा मनुवंसकेतुं विस्मापयन् विस्मितमात्मवृत्तौ सिंहोरुसत्त्वं निजगाद सिंहः अलं महीपाल तव श्रमेण प्रयुक्तमप्यस्त्रमितो वृथा स्यात् न पादपोन्मूलनशक्तिरंहः शिलोच्चये मूर्छति मारुतस्य कैलासगौरं वृषमारुरुक्षो पादार्पणानुग्रहपूतपृष्ठम् अवेहिमां किङ्करमष्टमूर्तेः कुम्भोदरं नाम निकुम्भमित्रम् अमुं पुरः पश्यसि देवदारुं पुत्रीकृतौषौ वृषभध्वजेन यो हेमकुम्भस्तननिःसृतानां स्कन्दस्य मातुः पयसां रसज्ञैः स्कन्दस्य मातुः पयसां रसज्ञः कण्डूयमानेन कटं कदाचित् वन्यद्विपेनोन्मथिता तुगस्य
अथैकमद्रे सतनया सुशोच सेनान्यमालीढमिवासुरास्त्रैः तदा प्रभृत्येव वनद्वीपानां त्रासार्थमस्मिन्नहमद्रिकुक्षौ व्यापारितस्सूलभृतां विधाय सिंहात्वमङ्कागतसत्त्ववृत्तिः तस्यालमेषाच्युदितस्य तृप्त्यै प्रदिष्टकाला परमेश्वरेण उपस्थिता शोणितपारणामे सुरद्विषश्चान्द्रमसि देव सत्त्वं निवरतस्य विहाय लज्जाम् गुरोर्भवान् दर्शितशिष्य भक्तिः शस्त्रेण रक्ष्यं यदि शक्य रक्ष्यं न ताद्य सहस्रवृतां चिणोति इति प्रगल्भं पुरुषाधिराजो मृगाधिराजस्य वचो निशम्य प्रत्याहतास्त्रो गिरिशप्रभावात् आत्मन्यवज्ञां शिथिलीचकार प्रत्यब्रवीचैनुमिष प्रयोगे तत्पूर्वभंगे वितथ प्रयत्नः जडीकृतस्त्र्यम्बकवीक्षणेन वज्रं मुमुक्षन्निव वज्रपाणिः सन्नुद्धचेष्टस्य मृगेन्द्रकामं हास्यं वचस्तद्यदहं विवक्षुः अन्तर्गतं प्राणभृतां हि वेद सर्वं भवान् भावमतोभिधास्ये मान्यः समे स्थावरजङ्गमानां सर्गस्थितिप्रत्यवहार हेतुः गुरोरपीदं धनमाहिताग्निर्न स्यात्पुरस्तादनुपेक्षणीयं शत्रुं मदीयेन शरीरवृत्तिं देहेन निर्वर्तयितुं प्रसीद दिनावसानोत्सुकबालवत्सा विसृज्यतां धेनुरियं महर्षेः अथान्धकारं गिरिगह्वराणां दंष्ट्रामयूखैः सकलानि कुर्वन् भूयः स भूतेश्वर पार्श्ववर्ती किञ्चिद् विहस्यार्थपतिं बभासे एकातपत्रं जगतः प्रभुत्वं नवं वयः कान्तमिदं वपुश्च अल्पस्य हेतोर्बहुहातुमिच्छन् विचारमूढः प्रतिभासि मे त्वं भूतानुकम्पा तव चेदियं गौ रेखा भवेत् स्वस्तिमति त्वदन्ते जीवन् पुनः सस्वदुपप्लवेभ्यः प्रजाः प्रजानाथ पितेव पासि अथैकधेनोरपराधचण्डाद् गुरो कृशानो प्रतिमाद्विवेशि शक्योऽस्य मन्युर्भवता विनेतुं कामकोटिसस्पर्शयता घटोऽग्निः तद्रक्षकल्याणपरं पराणां भोक्तारमूर्जस्वलमात्मदेहं महीतलस्पर्शनमात्रभिन्नं वृद्धं हि राज्यं पदमैन्द्रमाहुः एतावदुक्त्वा विरते मृगेन्द्रे प्रतिस्वनेनास्य गुहागतेन शिनोच्चयोऽपि क्षितिपालमुच्चैः प्रीत्या तमेवार्थमभाषतेव निशम्य देवानुचरस्य वाचं मनुष्य देवः पुनरप्युवाच धेन्वा तदध्यासितकातराक्ष्या निरीक्ष्यमाणः सुतरां दयालुः शतात् किल्त्रायत इत्युदग्रः छत्रस्य शब्दो भुवनेषु रूढः राज्येन किं तद्विपरीतवृत्तेः प्राणैरुपक्रोशमलीमसैर्वा कथं नु शक्यो नुनयो महर्षे विश्राणिनाचान्यपयस्वनीनाम् इमामनूनां सुरभेरवेः रुद्रौजसातु पहृतं त्वयास्यां सेयं स्वदेहार्पणनिष्क्रयेण न्याय्या मया मोचयितुं भवत्तः न पारणा स्याद्विहिता तवैवं भवेदलुप्तश्च मुनेः क्रियार्थः भवानपीदं परमानवयति महान् हि यत्नस्तव देवदारौ स्थातुं नियोक्तुर्न हि शक्यमग्रे विनास्य रक्ष्यं स्वयमक्षतेन किमप्यहिंसास्तव चेन्मतोऽहं यशः शरीरे भव मे दयालुः
एकांत विध्वंसि सुमद्विधानां पिंडे स्वनास्था खलु भौतकेषु संबंधमाभाषण पूर्वमाहुर्वृत्तः सनौ संगतयोर्वनान्ते तद्भूतनाथानुगणार्हसि त्वं संबंधिनो मे प्रणयं विहन्तुं तथेति गामोक्तवते दिलीपः सद्यः प्रतिष्ठं भविमुक्तबाहुः सन्न्यस्तशस्त्रो हरये स्वदेह मुपानयत्पिण्डमिवामिषस्य तस्मिन् क्षणे पालयतु प्रजानाम् उत्पत्स्यतः सिंहनिपातमुग्रम् अवाङ्मुखस्योपरि पुष्पवृष्टिः पपात विद्याधरहस्तमुक्ता उत्तिष्ठवत्सेत्यमृतायमानं वचो निशम्योत्थितमुत्थितः सन् ददर्श राजा जननीमिव स्वां गामग्रतः प्रस्रवणीं न सिंहं तं विस्मितं धेनुरुवाच साधो मायां मयोद्भाव्य परीक्षितोषि ऋषिप्रभावान्मयिनान्तकोऽपि प्रभु प्रहर्तुं किमुतान्यहिंस्राः भक्त्या गुरौ मयि अनुकम्पया च प्रीतास्मि ते पुत्रवरं वृणीष्व न केवलानां पयसां प्रसूतिम् अवेहि मां कामदुघां प्रसन्नां ततः समानीय समानितार्थी हस्तौ स्वहस्तार्जितवीरशब्दः वंशस्य कर्तारमनन्तकीर्तिं सुदक्षिणायां तनयं ययाचे सन्तानकामाय तथेति कामं राज्ञे प्रतिश्रुत्य पयस्वनीशा दुग्ध्वा पयः पत्रपुटे मदीयं पुत्रोपभुङ्क्ष्वेति तमादिदेश वत्सस्य होमार्थविधेश्च शेषं ऋषेरनुज्ञामधिगम्य मातः औधस्यमिच्छामि तवोपभोक्तुं षष्ठान् समुर्व्या इव रक्षितायाः इत्थं क्षितिसेन वसिष्ठधेनुर्विज्ञापिता प्रीततरा बभूव तदन्विता हैमवता च कुक्षेः प्रत्याययावाश्रममाश्रमेण तस्याः प्रसन्नेन्दुमुखप्रसादं गुरुर्नृपाणां गुरुवे निवेद्य प्रहर्षचिह्नानुमितं प्रियायै सशंसवाचा पुनरुक्त एव सनन्दिनीस्तन्यमनिन्दितात्मा षद्वत्सलो वत्सहुतावशेषं पपौ वसिष्ठेन कृताभ्यनुज्ञः शुभ्रं यभसो मूर्तमिवाति तृष्णः प्रातर्यथोक्तव्रतपारणान्त्रे प्रास्थानिकं स्वस्तयनं प्रयुज्य तौ दम्पती स्वां प्रतिराजधानीं प्रस्थापयामाश वसिष्ठः प्रदक्षिणीकृत्य हुतं हुताश मनन्तरं भर्तुरुरुन्धतीं च धेनुं सवत्सां च नृपः प्रतस्थे सन्मङ्गलोदग्रतरप्रभावः सोत्राभिरामध्वनिना रथेन सधर्मपत्नी सहितः सहिष्णुः ययावनुद्धात सुखेन मार्गं स्वेनेव पूर्णेन मनोरथेन तमाहितौत्सुक्यमदर्शनेन प्रजाः प्रजार्थव्रतकर्षिताङ्गं नेत्रैः पपुस्तृप्तिमनाप्नुवद्भिर्नवोदयं नाथ इवौषधीनां पुरन्दरश्रीः पुरमुत्पताकं प्रवेश्य पौरैरभिनन्द्यमानः भुजे भुजङ्गेन्द्रसमानसारे भूयः स भूमेर्धुरमाससञ्ज भूयः स भूमेर्धुरमाससञ्ज अथ नयनसमुत्थं ज्योतिरत्रेरिवद्यौः सुरसरिदिवतेजो वह्निनिष्ठ्यूतनैशं नरपतिकुलभृत्यै गर्भमाधत्तराज्ञी गुरभिरभिनविष्टं लोकपालानुभावैः। मित्रों, इस प्रकार से हम लोगों ने आज रघुवंश द्वितीय सर्ग के पारायण को सुना। आशा है आप लोग लाभान्वित हो रहे होंगे, इसलिए चैनल को लाइक शेयर एवं सब्सक्राइब करना ना भूलें। हार्दिक स्वागत, वंदन, अभिनंदन, धन्यवाद।